श्रीगणेशाय नमः अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकर्षिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमद् श्रीरामचन्द्रप्रीत्यर्थे जपे विनियोगः अथ ध्यानम् ध्याये धृतशरधनुषम् बद्धपद्मासनस्थम् पीतम् वासोवसानम् नवकमलदलस्पर्धिनेत्रं प्रसन्नम् वामाङ्कारूढ मुखकमल नीरदाभम् नानालङ्कारदीप्तं दधतमुरुजटां मण्डनं रामचन्द्रम् इति ध्यानम् रघुनाथस्य शतकोटि एकैकमक्षरम् एक पूसाम् महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामौ रामौ राजीवलोचनम् जानकी लक्ष्मणोपेतम् जटामुकुटमण्डितम् सासितू न धनुर्बाणपाणिनक्तञ्चरान्तकम् स्वलीलया जगत्रातुम् आविर्भूतमजं विभुम् रामरक्षां पठे प्राज्ञः पापघ्नीं सर्वकामदाम् शिरो मे राघवः पातु फालन्दशरथात्मजः कौसल्ये यो दृशौ पातु विश्वामित्रप्रियश्रुती घ्राणं मखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्नजित् मध्यम् पातु खरध्वंसि नाभिञ्जाम्बवदाश्रयः सुग्रीवेशः कटीपातु सखिनी हनुमत्प्रभुः उरूरघूत्तमः पातु रक्षः कुलविनाशकृत् जानुनी सेतुकृत्पातु जङ्घे दशमुखान्तकः पादौ विभीषणः श्रीदः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षाय सुकृती पठेत। सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिणश्चद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितौ रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति जगज्जैत्रेकमन्त्रेण रामनामनाभिरक्षितं यः कण्ठेद्धारयेत्तस्य करस्था सर्वसिद्धयः वज्रपञ्जरनामेदै यो रामकवचंस्मरेत् अव्याहताज्ञ सर्वत्र लभते जयमङ्गलम् आदिष्टवान्यथा स्वप्ने राम हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणाम् विरामः सकलापदाम् अभिरामस्त्रिलोकानां राम श्रीमान्सनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ फलमूलाशिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्येतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानाम् श्रेष्ठौ सर्वधनुष्मताम् रक्षः कुलनिहन्तारौ त्रायेतान्नो रघुत्तमौ आतसज्य धनुषा विश्वस्पृशा वक्षया शुगनिषङ्गसङ्गिनौ रक्षणाय मम राम लक्ष्मणा वग्रतः पथि सदैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन्मनोरथोऽस्माकौ रामः पातु स लक्ष्मणः रामो दाशरथि शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् अप्रमेयपराक्रमः इत्येतानि जपेन् नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः दुर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्यैर्न ते संसारिणो नरः रामौ लक्ष्मणपूर्वजौ रघुवरौ सीतापतिं सुन्दरं काकुत्स्थौ करुणार्णवौ गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रौ सत्यसन्धन् दशरथतनयौ श्यामलौ शान्तमूर्तिं वन्दे लोकाभिरामौ रघुकुलतिलकौ राघवौ रावणारिम् रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम, राम श्रीराम राम भरताग्रज राम राम श्रीराम रामरणकरकश राम राम श्रीराम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृह्णामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुर्नान्यञ्जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम् लोकाभिरामौ रणरङ्गधीरौ राजीवनेत्रौ रघुवंशनाथम् कारुण्यरूपं करुणाकरन्तौ श्रीरामचन्द्रं शरणं प्रपद्ये मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वा नरयूथ श्रीरामदूतं शरणं प्रपद्ये कूजन्तौ राम रामेति मधुरं मधुराक्षरम् आरुह्य शाखां वन्दे वाल्मीकिकोकिलम् आपदामपहरतारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामम् भूयो भूयो नमाम्यहम् भर्जनम् भवबीजानां मर्जनौ सुखसम्पदाम् तर्जनयमदूतानां राम रामेति गर्जनम् रामो राजमणिः सदा विजयते रामौ रमेशम् भजे रामेणाभिहता निशाचरचमू रामाय तस्मै नमः रामान्नास्ति परायणम् परतरौ रामस्य दासोऽस्म्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर राम रामेति रामेति रमे रामे, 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 रामे मनोरमे सहस्रनाम तत्तुल्यौ राम इति श्रीबुध कौशिक विरचितम् श्रीराम सम्पूर्णम् श्रीसीतारामचन्द्रारर्पणमस्तु